ॐ नमो भगवते श्रीरमणाय। ॐ श्रीगणपतिमुनिने नमः। ॐ श्री उमायै नमः। उमासहस्रम् अष्टमं शतकम् ఏకోనత్రింశస్తవకः నవవిధ భజనం మదలేఖావృత్తం. ఈ స్తవకములు నవవిధ భక్తులు ప్రస్తావింపబడినవి. ఆయుష్య భువనానాం చక్షుష్యాస్తి పురారేः కుల్వంతు ప్రమదం నః పార్వత్యాస్మితలేశాः నాత్యర్థాని నిరర్థం నేతవ్యాని దినాని अम्बायाश्चरितानि श्रोतव्यान्यनघानि उद्योगं कुरु जिह्वे संहर्तुं दुरितानि भूतान्यद्रिसुतायाः कीर्त्यन्तां चरितानि श्रीसक्तिर्विनिवार्या चिन्ता कापि न कार्या नित्यं चेतसि धार्या दीनानां गतिरार्या ज्ञातुं या गदितुं या श्रोतुं या श्वसितुं या द्रष्टुं यान्तरशक्तिस्तिष्ठात्र स्मृतिरेषा। बिभ्राजेन शताभं बिभ्राणं शिरसीन्दुं स्मर्तव्यं जगदम्बारूपं बाधुतपापं येषां स्यात्सरितप्तं प्रायश्चित्तमघेन रुद्राणी परसेवा प्रायश्चित्तममीषां तद्दीप्तं पदयुग्मं सेवे यत्र भवन्ति अङ्गुल्यो दश भानोर्भानूनां शतकानि नो चेत् कुष्यसि किञ्चिद्याचे वाचमतीते सेवां मातरुरीकुर्विष्टं मे कुरु मा वा। शल्वाणी चरणाचा पीठं पीवरकाणां बध्यस्थानमिदं स्यादुग्राणां दुरितानां स्कन्दाम्बापदपीठस्पृष्टं चेद्बलमाप्तम् एकैकं मम मंहस्वेकैकं कुलिशं स्यात् अम्भोजोपममघ्निं शम्भोः पट्टमहिष्याः अंहः संहतिमुग्रां संहर्तुं प्रणमामः। ये काळीपदवेशं नालीकं प्रणमन्ति नैषां किञ्चिदशक्यं नालीकं मम वाक्यम्। वासस्तेऽत्र समाप्तः पङ्केतो व्रजरूपं कालीं शङ्करनारीं कालेऽस्मिन् प्रणमामः। आषाढे तदवस्था भूभागानटतस्ते कामानां क्वनुपारः कामारेर्नमनारीं धन्यास्ते तु हिनाद्रिः कन्यां ये प्रणमन्ति अन्यानुन्नतशीर्षान् मन्ये वन्यलुलायान्। मन्दाराद्रिसुताङ्घ्रीदातारौ सदृशौ स्तः उत्कण्ठैः फलमाद्यादन्यस्तानतकण्ठैः कालस्यापि विजेतुः शर्वाणाश्चरणस्य एषोऽहं कविलोकक्ष्मापालोऽस्मि भुजिष्या। रक्ते दर्शय रागं रुद्राणी पदपद्मे चेतः पुष्यति शोभां सारस्सारवतोऽग्रे संशोध्यागमजालं सारांशं प्रवदामः स्कन्दाम्बापदभक्तेर्भुक्त्यै चाथ विमुक्त्यै वात्सल्यं गतिहीनेष्वा युष्यं सुकृतस्य भूयोभिः सह सख्यं श्रीहेतुष्विह मुख्यं श्लाघ्यं पुष्यति कामं प्रेमा स्वप्रमदायां शर्वाणी पदभक्ति नित्याय प्रमदाय। एकैवं बहुभेदा भिन्नत्वाद्विषयाणां प्रत्याभ्याधृतिरन्तः सा सूते फलभेदान्। हर्षं कञ्चन मातुर्मत्तो भक्तिभरेण तन्मन्नेश विधत्तां हेरम्बो मधलेखाः। एकोनत्रिंशत्स्तवकं समाप्तम्।